उपस्थितेभ्यः सर्वेभ्यः नमो नमः। अस्मिन् नवरात्रस्य पावनसन्दर्भे सर्वादौ नवदुर्गाविषये अहं किञ्चित् बोधयामि। हिन्दुधर्मविश्वासेन शाक्तेयाचारप्रकारेण च दुर्गायाः अथवा पार्वत्याः नवभेदाः नवदुर्गाः इति नाम्ना जायन्ते। नाम्ना ताः शैलपुत्री, ब्रह्मचारिणी, चन्द्रघण्टा, कूष्माण्डा, स्कन्दमाता, कात्यायनी, भद्रकाली अथवा कालरात्रि, महागौरी, सिद्धिदात्री च। नवरात्रोत्सवे प्रतिदिनं भक्ताः प्रत्येकां दुर्गारूपाम् आराधयन्ति। अद्य अहं नवदुर्गाणां षष्ठीं देवतां देवी कात्यायनीं प्रति लघुवाक्येन वदिष्यामि। नवदुर्गासु षष्ठी देवी कात्यायनी इति नाम्ना प्रसिद्धा। कात्यायनी भावेन एव देवी महिषासुरं मारितवती। नवरात्रोत्सवे षष्ठमे दिने पार्वत्याः कात्यायनीभावः विशेषेण भक्तैः आराध्यते। कात्यायनी देवी चतुर्भुजा, सिंहारूढा च। तस्याः एकस्मिन् करे खड्गः, अन्यस्मिन् करे पद्मं वर्तते। शिष्टयोः करयोः अभयमुद्रा तथा वरमुद्रा तया प्रदर्श्यते। एतेन रूपेण सा देवी भक्तान् अनुगृह्णाति। सा स्वर्णवर्णा, उग्रनेत्रा, दिव्याभरणभूषिता च। तस्याः प्रीत्यै वयं तस्याः मूलमन्त्रं जपामः। ॐ देवी कात्यायन्यै नमः। ॐ देवी कात्यायन्यै नमः। ॐ देवी कात्यायन्यै नमः। सा देवी कात्यायनी अस्मान् सर्वेषु दुरितेषु रक्षतु, अस्मभ्यम् ऊर्जं ददातु, अस्माकं जीवितम् ऐश्वर्यपूर्णं करोतु। ॐ देवी कात्यायन्यै नमो नमः इत्युक्त्वा अहम् उपसंहरामि। धन्यवादः। नमो नमः।